दुर्गाय च हरण्याय च नमो दुष्णवे च विमृशाय च नमो धूताय च प्रहिताय च नमो शङ्गिने केशधमते च नमः तीक्ष्णे शिवे च युधने च नमः स्वायुधाय च सुधन्वने च नमस्तुत्याय च पत्याय च नमः ख्यात्याय च नित्याय च नमः सूर्याय च सरस्याय च नमो नाभ्याय च वैसन्ताय च नमः कूप्याय च भट्याय च नमः वर्चाय च वर्षाय च नमः मेघ्याय च विद्युत्याय च नमः इंद्रियाय च आदित्याय च नमः वात्याय च लक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर नमः सोमाय च అక్కడే పెట్టా